कुक्षित्पासमलां जयस्वामलक्ष्मीं नसाम्यहम् आभूते समवृद्धिस्थ सर्वान्यद्मे गृहात् गन्धद्वारान्द्रां दृशां नित्यपुष्टाङ्गरीषिणीम् ईश्वरेकं सर्वभूतानां तामेवह्वये श्रियं श्रीर्मे भजतु अलक्ष्मीर्मे नश्यतु मनसः काममाकोतिं वाचः सत्यमसेमहि वसो नागं रूपमन्नस्य मयश्री श्रियायतं यशः कर्धमेन प्रजापोतमयसम्भवकर्दमा श्रियं वासय मे कुले मातरं पद्माल्नि गृहे निज देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्मालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां यः करणीं यश्चिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह ताम् आवाह जातवेदो लक्ष्मीपरपगामिनीं यस्यां हिरण्यं प्रभूतां गावो दास्योऽस्मिन् विन्देयं पुरुषानहं यशश्च प्रेतो भूत्वाजुः पद्मानने पद्मपूर्व पद्माक्षी पद्मसम्भवे तमां भजस्व पद्माक्षी येन सौख्यं लभाम्यहम् अस्वदायै च गोदायै महाधने धनं मे जुषितां देवी सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यं हस्तस्वाजाभिगोरदम्